वैदिकी संस्कृतिः पुण्या पुरुषार्थ चतुष्टयम् सृष्ट्वा लोकान् पुनात्येषा सत्याचार गुणप्रदा। वैदिक संस्कृति संपोषकेभ्यः पुरुषार्थ चतुष्टय संधारकेभ्यः वार्तावली समीक्षकेभ्यः सस्वागतं नमः। अहमस्मि नारायण दत्त मिश्रः एषः। सत्याचार गुणप्रदां विविध विद्या संभृतां भारतीयां संस्कृतिं प्रकाशयन्तः प्रियाः प्रेक्षकाः नीतीश भारद्वाजः अयमहमपि भवतां समेषामपि सनमनं सहृदयं च समाचरामि इह स्वागतम्। नीतीश, संस्कृतिः खलु जीवनस्य अन्तरङ्गं स्वरूपं प्रकाशयति। अतः भारतीय संस्कृति संदर्भे तु तदन्तरङ्गस्वरूपं प्रकाशयन्ति नीतिग्रन्थेषु उद्धृतानि सुभाषितानि। समुचितम्। दर्शकाः, कार्यक्रमस्य समारम्भे सर्वादौ तावत् संस्कृति प्रकाशकं सुभाषितम् इह शृण्वन्तु। कारुण्येनात्मनो मानं तृष्णां च परितोषतः उत्थानेन जयेतन्द्री वितर्कं निश्चयात् जयेत् वितर्कं निश्चयात् जयेत्। दूसरों के प्रति करुणा भाव रखने से आत्मसम्मान प्राप्त होता है और संतोषी होने से तृष्णा पर विजय प्राप्त होती है। पुरुषार्थ द्वारा आलस्य तथा वितर्क अर्थात आधारहीन आशंकाओं पर निश्चय ही विजय प्राप्त करें। Self-respect is achieved by showing kindness or compassion to others. Greed is overcome by being satisfied at one's fortune in life. One must conquer laziness, dubious reasoning, and indecisiveness by exertion and entrepreneurship. यत्र विश्वं भवत्येकनीडम् इत्येवं विधाः भारतीय संस्कृतेः उद्घोषाः अस्मासु विश्वबन्धुत्वभावं जागरयन्ति। एतादृशाः अनेके मन्त्रांशाः श्लोकभागाः वा मानवस्य मानवत्वं सत्कार्येषु सहभागित्वं च वर्णयन्ति। वीक्षकः सहभागपरः कार्योत्कर्षता ख्यापकः तु अस्ति अस्माकम् अग्रिमः प्रभागः। आम्, अधुना प्रवाही वार्ताक्रमे अवलोकयन्तु इह गतसप्ताहे जातान् जागतिकान् घटनाक्रमान्। प्रधानमन्त्री नरेन्द्र मोदी गुजरात राज्यस्य केवडिया स्थलस्थे एकता नगरे 80,200,कोटितः अपि अधिकमुद्रायाः विभिन्नानां विकासपरियोजनानाम् उद्घाटनं शिलान्यासं च कृतवान्। अत्रान्तरे प्रधानमन्त्री तत्र परियोजना सम्बद्धाम् एकां प्रदर्शनीमपि अवलोकितवान्। प्रधानमन्त्री नरेन्द्र मोदी स्पेन् देशस्य प्रधानमन्त्रिणा पेड्रो साञ्चेज इत्यमुना समं प्रतिनिधिमण्डलस्तरीयां वार्तां समाचरितवान्। अत्रान्तरे देशद्वय मध्ये अनेकेषु क्षेत्रेषु सहयोगपरा सहमतिः अपि सञ्जाता। सममेव प्रधानमन्त्रिद्वयेन गुजरात राज्यस्य वडोदरा स्थले टाटा एयरक्राफ्ट कॉम्प्लेक्स इत्येतस्य परिसरस्य संयुक्तरूपेण उद्घाटनमपि कृतम्। केन्द्रमिदं भारतीय सेनायै विमानानां निर्माणं करिष्यति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः आर्टिस्ट इन रेसिडेन्सी इत्याख्ये कार्यक्रमे सहभागितां समाचरितवती। राष्ट्रपतिभवनस्य सांस्कृतिक केन्द्रे आयोजिते एतस्मिन् कार्यक्रमे राष्ट्रपतिना कलाकृतयः अवलोकिताः, कलाकाराः च प्रशंसिताः। सममेव राष्ट्रपतिवर्या कलाकारैः समं संवादमपि कृतवती। उपराष्ट्रपतिः जगदीप धनखडवर्यः बेंगलुरु नगरे सुवर्णभारती महोत्सवे श्रृंगेरी श्री शारदा पीठेन आयोजिते नमः शिवाय इत्यस्मिन् पारायणे मुख्यातिथिरूपेण अध्यक्षतां कृतवान्। अत्रावसरे असौ उक्तवान् यत् धर्मः भारतीय संस्कृतेः मौलिकावधारणात्वेन अस्ति, यो हि जीवनस्य समस्तपक्षेषु मार्गदर्शनं करोति। सुप्रसिद्धः अर्थशास्त्री लेखकः च विवेक देवरायः दिवं प्रयातः। 69 प्रधानमन्त्रिणः आर्थिक परामर्श परिषदः अध्यक्षः विवेक देवरायः संस्कृतानुरागी अथ महाभारतादिनैकग्रन्थानाम् आङ्ग्लभाषानुवादकः अपि आसीत्। स्पेन् देशस्य पूर्ववर्ति भागे प्रलयङ्कारिणः जलप्लवकारणात् 1,000,000 मृताः। तत्र समुद्धारकार्ये तत्पराणि दलानि कुप्रभावितजनान् अभिलक्ष्य अन्वेषण समुद्धारादिकार्ये सम्पृक्तानि दृश्यमानानि सन्ति।
भारतीय विद्वत् परिषदः पर्याय श्री पुत्तिगे मठस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य च संयुक्तोपक्रमे उडुपी कृष्णमठे 51तमम् अखिल भारतीय प्राच्य विद्या सम्मेलनम् आयोजितं गतम्। अत्रान्तरे संस्कृत जगतः विद्वांसः शोधाध्ययनरताः छात्राः सम्मिलिताः जाताः, यत्र भारतीय सांस्कृतिक वैविध्यं ससंस्कृतं सर्वसमक्षं प्रस्तुतं गतम्। अयि समीक्षणपराः दर्शकाः, प्रवाहिवार्तासु स्पष्टं हि श्रुतं दृष्टं च भवद्भिः यत् सनातनसंस्कृतेः प्रकाशनार्थं देशे सन्ततं समाचर्यमाणाः सन्ति अनेके कार्यकलापाः। अथ एतस्मिन्नेव क्रमे सद्य एव समायोजितं गतं विशिष्टं प्राच्यविद्यासम्मेलनमपि। दर्शकाः अवलोकयन्तु इह उडुपीनगर्यां समायोजितस्य अखिल भारतीय प्राच्यविद्या सम्मेलनस्य वैशिष्ट्यख्यापकं वृत्तविशेषं हि एतम्। कर्नाटकराज्यस्य आध्यात्मिकराजधानी उडुपिः। उडुपीक्षेत्रे च 8 मठाः भगवतः श्रीकृष्णस्य दिव्यसन्निधौ विलसन्ति। द्वैतमतप्रतिष्ठापनाचार्याणां मध्वाचार्याणां जन्मभूमौ 8 द्वैतसम्प्रदायस्य पीठाधिपतयः भारतीयभाषाणां प्रचारं विशेषरूपेण संस्कृतस्य शास्त्राणां संवर्धनं कुर्वन्ति। भारतीय विद्वत् परिषदः पर्याय श्री पुत्तिगे मठस्य अथ केन्द्रीय संस्कृत विश्वविद्यालयस्य संयुक्तोपक्रमे उडुपी कृष्णमठे सद्य एव आयोजितं गतं 51तमं त्रिदिवसात्मकम् अखिल भारतीयं प्राच्य विद्या सम्मेलनम्। भारतस्य बौद्धिकैतिहासिक स्थलभूतायाम् उडुपी नगर्यां संस्कृत जगतः विविधाध्यात्मिक धार्मिक क्षेत्रेभ्यः आगताः विद्वांसः भारतीय संस्कृतेः संस्कृत शास्त्रीयाणां विषयाणां विविध शाखानां च विशेषज्ञाः अथ संस्कृतमाश्रित्य एव शोधाध्ययनरताः विभिन्न राज्यानां छात्राः सम्मिलिताः जाताः। प्राच्यविद्या सम्मेलनमेतत् श्रीकृष्णस्य दिव्यसन्निधौ नैकेषां यतीनां महापुरुषाणां च भव्योपस्थितौ अभवत्। भारतीय प्राच्यविद्यायाः प्रसारोद्देश्येन अत्र भारतीय ज्ञानपरम्परां चाश्रित्य अनेकाः संवादगोष्ठ्यः समाचरिताः जाताः। अत्रान्तरे प्राच्यविद्या वस्तुतः भारतीयविद्या एवेति सविस्तरं ख्यापितवान् केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर श्रीनिवास वरखेडीवर्यः। प्राच्यविद्या इति पाश्चात्यानां परिकल्पना, तर्हि भारतीयानां परिकल्पना का स्यात्? वस्तुस्तु अधुना भारतस्य विकासयात्रायां पाश्चात्यैः यदभिधानं दत्तं तस्य अभिधानस्य विषये अस्माकं विवादः विप्रतिपत्तिः नास्ति, परन्तु तत्र तत्पृष्ठतः ये विचाराः आसन्, तत्पृष्ठतः याः कूटनीतयः आसन्, तेषु विषयेषु अस्माभिः जागरूकैः भाव्यम्, अस्माभिः तद्विषये परिवर्तनं करणीयं। यथा गङ्गायाम् अन्यप्रवाहाः प्रविशन्ति चेदपि ते यथा शुद्धाः भवन्ति, तथा अस्माकं भारतीयविद्यासु प्राच्यविद्यापि अन्तर्गता स्यात्। प्राच्यविद्या नाम्ना ओरियेण्टल् स्टडीस् नाम्ना अन्ताराष्ट्रीय ख्यातिर्वर्तते, परन्तु तासां विद्यानां भारतीयविद्यात्वेन अस्माभिः प्रचारः करणीयः इति मे मतिः। अखिल भारतीय प्राच्य विद्या सम्मेलने अत्र केन्द्रीय संस्कृत विश्वविद्यालयेन इदं प्रथमतया 50 संख्याकाः विविधाः ग्रन्थाः लोकार्पिताः। उपसहस्रं शोधपत्राणि नानाराज्येभ्यः समागताः विद्वांसः विदुष्यः शोधछात्राः च प्रस्तुतीकृतवन्तः। चतुर्वेदघोषः, यक्षकला प्रस्तुतिः, विद्वत् सम्माननं, ग्रन्थानां लोकार्पणं, महामहोपाध्यायः इति उपाधिप्रदानम् इत्यादयः विशिष्टाः कार्यक्रमाः सम्मेलनस्य अङ्गभूताः आसन्। सर्वसंस्कृतविश्वविद्यालयानां कुलपतिसमावेशोऽपि सम्मेलने सङ्घटितः। द्वैतमतप्रतिष्ठापनाचार्याणां मध्वाचार्याणां जन्मभूमिः उडुपिः एव। अस्य सम्मेलनस्य च आयोजनाय विशेषतया उडुपीक्षेत्रं स्वीकृतमिति। भारतीय विद्वत् परिषद् द्वारा अस्य सत्रस्य आयोजनं करणीयमिति चिन्तितं, तथा कुत्रचित् ज्ञानक्षेत्रे करणीयमिति अस्माकं मनसि आगतं। किमर्थमित्युक्ते भारतीय विद्वत् परिषत् नाम
भारते विद्यमानानां सर्वेषां विदुषां समवायः, अतः ज्ञानक्षेत्रे एव भवतु इति चिन्तितं। तथा प्रथमं मनसि आगतं उडुपिक्षेत्रं। किमर्थमिति अत्र दर्शनानाम् उद्भवः जातः, महान्तः विद्वांसः अत्रैव उद्भूताः, तदर्थम् अत्रैव कुर्मः इति अस्माकं मनसि आगतम्। अतः अत्र वयम् आगत्य अत्रत्य पुत्तिगेमठस्य स्वामिपादानां सविधे निवेदितं। तदानीं ते अपि उत्साहेन सन्तोषेण अङ्गीकृतवन्तः। सर्वविधव्यवस्थां वयमेव कुर्मः, अत्रैव करणीयमिति तेषामपि अनुग्रहः आसीत्। अष्टावधान कार्यक्रमः एकः विशिष्टः कार्यक्रमः वर्तते। अत्र हि अवधानी मध्ये उपविशति। तम् उभयतः पृच्छकाः उपविश्य अवधानिनः अवधानपरीक्षणं कुर्वन्ति। सावधानं सर्वेषां समाधानं कुर्वन् आशु कवितां रचयति अवधानी। अवधानभङ्गः अवधानिनः न भवति इत्येव विशेषः। संस्कृतेन मनोविनोदाय एषः कार्यक्रमः प्रशस्तः। सम्मेलनस्य एतस्य आयोजनानुषङ्गेण विविध सांस्कृतिकप्रस्तुतयः अपि आयोजिताः। विशिष्य गाननाटकसम्बद्धप्रस्तुतिभिः भारतीय सांस्कृतिकवैविध्यं ससंस्कृतं सर्वसमक्षं भव्यतया पुरस्कृतम्। कार्यक्रमाङ्गतया तद्भारतम् इति नृत्यरूपकं निरुपमा राजेन्द्रगणेन प्रस्तुतम्। उडुपी संस्कृत महाविद्यालयस्य छात्रैः यक्षगानम् इति लोकनृत्यं पारम्परिकरीत्या वर्णमय वेशभूषाभिः प्रस्तुतम्। अखिल भारतीय प्राच्य विद्या सम्मेलने भोपालस्य श्रीनाट्यम् इति कलासमूहेन षोडश संस्कारः इति रूपकं प्रदर्शितम्। वस्तुतः षोडश संस्कारः भारतीय ज्ञानपरम्परायाः वैशिष्ट्यं ख्यापयति। गर्भाधानात् आरभ्य अन्त्येष्टिं यावत् षोडश संस्काराः सन्ति। एतेषां संस्काराणां रङ्गमञ्चे अभिनयमाध्यमेन प्रदर्शनं चातुर्यमूलं वर्तते। मध्यप्रदेशस्य श्रीनाट्यम् इति कलासंस्थायाः कुशीलवानां षोडश संस्कार नामकस्य रूपकस्य अभिनवरूपेण प्रस्तुतीकरणे नैपुण्यं नूनमस्ति प्रशंसार्हम्। एताः संस्कृतभाषान्वितप्रस्तुतयः दर्शं दर्शं सभ्याः मन्त्रमुग्धाः अभवन्। वस्तुतः अनेन सम्मेलनेन संस्कृतप्राचीनविद्यायाः प्रचारः प्रसारः संस्कृतेः रक्षणं च नूनं भविष्यति। एवं कर्णाटकराज्ये प्रथमवारम् आयोजितम् इदं सम्मेलनं विशिष्टैः शैक्षिकैः सांस्कृतिकैः धार्मिकैश्च कार्यक्रमैः सुसम्पन्नम्। संस्कृतं सर्वसंसेव्यं भविष्यं संस्कृताश्रितम् इति नूनं वक्तुं शक्यते। नीतीश भारद्वाज विहितं वार्तावलीवृत्तं डीडी न्यूज़। अद्भुतं हि कार्यक्रमस्य विवरणं वीक्ष्य नूनम् अस्माकं दर्शकाः भारतीय ज्ञानपरम्पराः प्रति इतोपि आकृष्टाः भवेयुः इति मन्ये। अस्तु, यथा भारतीय संस्कृतिः अनुदिनम् उत्कर्षता शिखरम् अग्रत्वं प्रति च गच्छति, तथैव कार्यक्रमः अपि अधुना अग्रत्वं प्रतीक्षते। दर्शकाः, कार्यक्रमे साम्प्रतं क्रमः समायातः साक्षात्कार विशेष प्रभाग प्रसारणस्य। एतस्मिन् हि संवाद विशिष्टे प्रभागे अद्य विशेष संवादार्थं साधित संपर्कः अस्ति पर्याय श्री पुत्तिगे मठस्य प्रमुखः श्री सुगुणेन्द्र तीर्थ स्वामी वर्यः। तावत् अवलोकयन्तु श्री सुगुणेन्द्र तीर्थ स्वामिना सह साधितं भारतीय ज्ञान प्रकाशकं साक्षात्कार विशेषं हि एतम्।
पूज्यः सर्वादौ दूरदर्शनपक्षतः वार्तावल्याः पक्षतः भवतां चरणकमलेषु नमस्कारान् समर्पयामि। पूज्यः सर्वादौ अहं प्रष्टुम् इच्छामि यत् पुत्तिगे मठस्य वैश्विकविस्तारः कथं भवद्भिः सम्पादितः, भवतां लक्ष्यं च किमस्ति? पुत्तिगे मठस्य समस्तलोके शाखाः सन्ति। सर्वत्र जनानां धार्मिकबुद्धिजागृतिः एतादृशशाखाभिः क्रियते। यथा वैदान्तिकविषयस्य तत्र परिमितिः नास्ति, तथा वैदान्तिकविषय अध्येतॄणाम् अपि परिमितिः नास्ति। अतः सर्वत्र अस्माभिः तत्त्वप्रचारः भक्तिप्रचारः क्रियते। एतादृशप्रचारार्थं सर्वत्र अस्माभिः शाखाश्च स्थापिताः सन्ति। अतः अस्माकं पुत्तिगे मठस्य वैश्विकस्तरे महत् कार्यं प्रचलति इति वक्तुं महान् सन्तोषः। तत्र कोटिगीतालेखनयज्ञस्य उद्देश्यं किमस्ति? धर्मरक्षणं प्रधान उद्देशः। इदानीं सनातनधर्मस्य आधारः भगवद्गीता। यदि भगवद्गीता रक्षिता भवति, समग्र हिन्दुसमाजः हिन्दुधर्मश्च रक्षितः भवति। अतः सद्विचारस्य प्रचारः सर्वत्र कर्तव्यः इति अस्माकम् आशयः। एवञ्च इदानीन्तनसमये सर्वत्र टेन्शन् तत् वर्धमानं वर्तते, जनानां बहु टेन्शन् वर्तते। अतः तादृश टेन्शन् द्वारा सर्वम् इदानीं शान्तिः सर्वा गता भवति। अतः तदर्थं मनश्शान्ति समाधानम् एतदर्थं गीतायाः प्रचारः अस्माभिः सङ्कल्पितः वर्तते। पूज्यः भवतां मार्गदर्शने गीतामन्दिरे उदयात् अस्तं यावत् गीतापारायणं निरन्तं प्रचलति। अस्य परिणामः कीदृशः अस्ति? गीतापारायणेन मनश्शुद्धिः मनस्समाधानम् इति अन्ततः। एवं बहिः गीतापारायणेन धार्मिकसमाजस्य जागृतिः। वयं सर्वे अपि भगवद्गीतानुसारिणः इति भावनया सर्वत्र एकीभावः अनुभूतः भवति। अतः समाज एकीकरणार्थं भगवद्गीता अत्यन्तम् आवश्यकी इति अस्माकं चिन्तनं वर्तते। तत्र संस्कृतभाषायाः प्रचारे, शास्त्राणां रक्षणे च पुत्तिगे मठस्य योगदानम् अधिकृत्य कृपया वदतु। अस्माकं मठस्य मुख्य उद्देशः संस्कृतसाहित्यस्य वेदान्तसाहित्यस्य रक्षणमेव वर्तते। तदनुसारेण एकः शोधसंस्थानं तावत् स्थापितं वर्तते, रिसर्च् सेण्टर्, वादिराज रिसर्च् सेण्टर् इति। तत्र अनेकग्रन्थानां विमर्शः, तदनन्तरं ग्रन्थानां प्रकाशनञ्च क्रियमाणं वर्तते। एतत्तु प्रधानकार्यक्रमः। तदङ्गतया अस्माभिः 1 कोटिजनैः भगवद्गीतालेखनञ्च प्रारब्धं वर्तते। तदनन्तरं सर्वत्र जगति यत्र यत्र सज्जनाः सन्ति तेषां जनानां धार्मिकसेवां कर्तुम् अस्माकं शाखाः सदा सिद्धाः सन्ति। एवं स्कूलु, विद्यापीठं, तदनन्तरं देवालयः इत्यादि अनेक योजनाः सन्ति। तादृशयोजनरूपेण विश्वस्तरे भगवद्गीतायाः हिन्दुधर्मस्य प्रचारः भवेत् इति अस्माकम् आशयः वर्तते। तत्र संस्कृतपरिवारस्य कृते भवतां सन्देशः कः, भवताम् उपदेशश्च कः? प्रचारार्थं सर्वे संस्कृतज्ञाः, संस्कृताभिमानिनः एकत्र समाहिताः भवेयुः। सङ्घीयशक्तिः कलयुगे, यदि सङ्घशक्तिः जागृता भवति एतादृश किमपि कर्तुं शक्यते। तद्दृष्ट्या एतादृश संस्कृतपरिरक्षणस्य यः उद्देशः वर्तते सः महान् उद्देशः इति वयं चिन्तयामः। पुत्तिगे मठस्य संस्कृतेन सम्बद्धाः भविष्यद्योजनाः काः सन्ति? तत्र संस्कृतशिबिराणि कर्तव्यानि इति अस्माकं आशयः वर्तते। एवं संस्कृतपरीक्षाधिकम् अन्यान्यशास्त्रेषु ये सम्यक् पठन्ति तेषां परीक्षां कृत्वा सम्भावनादिकं दातव्यम् इति। ग्रन्थालयस्य संरक्षणम्, एवं शोधसंस्था, तदनन्तरं तत्र पुस्तकस्य प्रकटनञ्च इति अनेके कार्यक्रमाः सन्ति। मम अग्रिमः प्रश्नः अस्ति यत् उडुपीक्षेत्रे प्रथमतया अखिलभारतीयप्राच्यविद्यासम्मेलनम् आयोजितमस्ति। भवताम् आशीर्वादेन सम्मेलनमेतत् सफलमपि अभवत्।
एतद्विषये किञ्चित् वदन्तु। उडुपि मध्ये एतादृश प्राच्य भारतीय संस्कृतेः रक्षणार्थं यत् अधिवेशनं प्रचलत् वर्तते तद् अत्यन्तम् अभिनन्दनार्हम् इति अस्माभिः चिन्त्यते। उडुपि तावत् पूर्वमपि सप्तशतपूर्वेभ्यः समग्र तत्र वादविवादः इत्यादि प्रचलितः आसीत्। तत्र पण्डितानाम् अपि संख्या बहु आसीत्। एतादृश ज्ञानभूमौ एतत् भारतीय प्राच्यविद्यासंस्था स्वाधिवेशनं करोति इत्येव अतीव सन्तोषजनकम् इति वयं भावयामि। परमपूज्याः, भवन्तः वार्तावल्यां साक्षात्कारं दत्तवन्तः, दर्शकाणां संस्कृतज्ञानम् उत्साहं च वर्धितवन्तः। अतः भवतां चरणकमलेषु कोटिशः प्रणामान् समर्पयामि। समस्त दूरदर्शन प्रेक्षकाणाम् अस्माकं शुभाशयः। भगवद्गीता प्रचारकर्मणि भवन्तोपि अस्मत्साकम् आगच्छन्तु। कोटिगीतालेखनयज्ञ पवित्रकर्मणि सर्वेपि भागं भवन्तु इति वयम् आशास्महे। ज्ञानप्रवर्धकैः संस्कृतिप्रकाशकैः स्वामिवर्यस्य विचारैः नूनं सर्वे उपकृताः भवेयुः। अवश्यं वीक्षकाः संस्कृतसाहित्यपरं ज्ञानम् एवं साक्षात्कृतं भवद्भिः। इदानीं समयः समागतः संस्कृताश्रितस्य सङ्गीतनिर्झरीति क्रमस्य प्रसारणस्य। एतस्मिन् हि सङ्गीतक्रमे सुमधुरस्वरेण ध्वन्यङ्कितं दृश्याङ्कितं चित्ताह्लादकं च संस्कृतसङ्गीतं शृण्वन्तु भवन्तः। किमपि रहसि वनसि वक्तुं वदने दुदृते। किमपि रहसि वनसि वक्तुं वदने दुदृते। हृदयलपितमपि तु विदितमेव तथैव। संगीतं कस्मै न रोचते, अर्थात् संगीतभक्त्या तु सर्वे एव भवन्ति आह्लादिताः। निश्चयेन। परं दर्शकाः अत्र कार्यक्रमाय नियतः अर्धहोरात्मकः कालः अपि अस्माभिः अवश्यं भवति अवधेयः। अतः कालः तु साम्प्रतं प्रायः एतस्य अङ्कस्य समाप्तिं सूचयति। तर्हि वीक्षकाः अग्रिमसप्ताहे पुनरागन्तुं साम्प्रतम् अनुज्ञापयन्तु अस्मान्। अथ कार्यक्रमस्य विषये निजविचारान् अवश्यं लिखन्तु इति सविनयं निवेदनम्। तावत् सोत्साहं सावधानं च उत्सवानुभवविशेषं हृदि सन्धारयन्तः स्वस्थाः सन्तिष्ठन्तां, संस्कृतं च सेवन्तां। नमो नमः।